श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डं द्वादशः सर्गः। दशरथस्तु रामगुणान् प्रशस्य लस्य वननिर्वासने दोषाभावं दर्शयित्वा ईदृग्वरयाचन निर्बन्धात् कैकेयीं शिन्तिलयितुं प्रायतत। सा तु शैब्धादीन् दृष्टान्तीकृत्य तादृग्भवान् वरदानेनैव पौरुषभागिति स्वनिर्बन्धं द्विर्बबन्ध। स तु परुषोक्तिभिस्तां विगर्ह्य निर्बन्धं त्याजयितुं पादपतनेनापि प्रायतत। तत श्रुत्वा महाराज कैकेय्या दारुणं वचः चिन्तामभिसमापेदे मुहूर्तं प्रतताप च किन्नु मेयं दिवा स्वप्नाश्चित्तमोहोऽपि वा मम अनुभूतोपसर्गो वा मनसो वाप्युपद्रवः। इति सञ्चिन्त्य तद्राजा नाध्यगच्छत् तदा सुखं प्रतिलभ्य ततः संज्ञां कैकेयी वाक्यतापितः। व्यतितो विल्लवश्चैव व्याघ्रीं दृष्ट्वा यथा मृगः असंवृतायामास असीनो जगत्यां दीर्घमुच्छ्वसन्। मण्डले पन्नगोरुद्धो मन्त्रैरिव महाविशः अहो धिकिति सामर्षो वाचमुक्त्वा नराधिपः। मोहमापेधिवान् भूय शोकोपहतमे चेतनः चिरेण तु नृपसंज्ञां प्रतिलभ्य सुदुःखितः। कैकेयीमब्रवीत् क्रुद्धो निर्दहान्निव तेजसा नृशंसे दुष्टचारित्रे कुलस्यास्य विनाशिनी। किं कृतं तव रामेण पापे पापं मयापि वा सदा ते जननी तुल्यां वृत्तिं वहति राघवः। तस्यैवं त्वमनर्थाय किं निमित्तमिहोद्यता त्वं मयात्मविनाशाय भवनं स्वं निवोषिता। अविज्ञाना नृपसुता व्याला तीक्ष्णविषा यथा जीवलोको यदा सर्वो रामस्याः गुणस्तवं जीवलोको यदा सर्वो रामस्याः गुणस्तवम् अपराधं कमुद्दिश्य त्यक्ष्यमीष्टमहं सुतं कौसल्याञ्च सुमित्राञ्च त्यजेयमपि वा श्रियम्। जीवितं चात्मना रामं तत्त्वेव पितृवत्सलं परा भवति मे प्रीतिर्दृष्ट्वा तनयमग्रजम्। अपश्यतस्तु मे रामं नष्टं भवति चेतनं तिष्ठेल्लोको विना सूर्यं सस्यं वा सलिलं विना न तु रामं विना देहे तिष्ठेन्तु मम जीवितं। तदलं त्यज्यतामेष निश्चयः पापनिश्चये अपि ते चरणे मूर्ध्ना स्पृशाम्येष प्रसीद मे। किमर्थं चिन्तितं पापे त्वया परमदारुणम् अत जिज्ञाससे मां त्वं भरतस्य प्रिया प्रिये। आस्तु यत्तवया पूर्वं व्याहृतं राघवं प्रति समे ज्येष्ठसुतः श्रीमान् धर्मज्येष्ठ इतीव मे। तत्त्वया प्रियवादिन्या सेवार्थं कथितं भवेत् तच्छ्रुत्वा शोकसन्तप्ता सन्तापयसि मां भृशम्। आविष्टासि गृहे शून्ये सा त्वं परवशङ्गता। इक्ष्वाकूनां कुले देवी सम्प्राप्तः सुमहानयम् अनयो नयसम्पन्ने यत्र ते विकृता मतिः। न हि किञ्चिदयुक्तं वा विप्रियं वा पुरा मम अकरोस्वं विशालाक्षी तेन न
श्रद्धामिते ननुते राघवस्तुल्यो भरतेन महात्मना बहुशो हि स्म बाले त्वं कथाः कथयसे मम तस्य धर्मात्मनो देवी वने वासं यशस्विनः कथं रोचयसे भीरु नववर्षाणि पञ्च च अत्यन्तसुकुमारस्य तस्य धर्मे कृतात्मनः कथं रोचयसे वासं अरण्ये वृषदारुणे रोचयस्यभिरामस्य रामस्य शुभलोचने तव शुश्रूषमाणस्य किमर्थं विप्रवासनं रामो हि भरताद् भूयस्तव शुश्रूषते सदा विशेषं त्वयि तस्मात् तु भरतस्य न लक्षये शुश्रूषां गौरवं चैव प्रमाणं वचनक्रियां कस्तु भूयस्तरं कुर्याधन्यत्र पुरुषशभात् बहूनां त्रिसहस्राणां बहूनां चोपजीविनां परिवादोपवादो वा राघवेनोपपद्यते सान्त्वयन् सर्वभूतानि रामः शुद्धेन चेतसा गृह्णाति मनुजव्याघ्र प्रियैर्वियशयवासिनः सत्त्वेन लोकान् जयति द्विजान्दानेन राघवः गुरुं शुश्रूषया वीरो धनुषा युधि शात्रवान् सत्यं दानं तपस्त्यागे त्यागो मित्रता शौचमार्जवं विद्या च गुरुशुश्रूषा ध्रुवान्येतानि राघवे तस्मिन्नार्जवसम्पन्ने देवी देवोपमे कथं पापमाशंससे रामे महर्षि समतेजसि न्यस्मराम्यभि अप्रियं वाक्यं लोकस्य प्रियवादिनः सकथं त्वत्कृते राम वक्ष्यामि प्रियमप्रियं क्षमायस्मिन् तपस्त्यागः सत्यं धर्मकृतज्ञता अप्यहिंसा च भूतानां नमृते तमृते गतिर्मम मम वृद्धस्य कैकेयी गतान्तस्य तपस्विनः दीनं लालप्यमानस्य कारुण्यं कर्तुमर्हसि पृथिव्यां सागरान्तायां यत्किञ्चिदधिगम्यते तत्सर्वं तव दास्यामि मा च त्वं मृत्युमाविश अञ्जलिं कुर्मि कैकेयी पादौ चापि स्पृशामि ते शरणं भव रामस्य माधर्मो मामिह स्पृशेन् इति दुःखाभिसंतप्तं विलपन्तम् अचेतनं घूर्णमानं महाराजं शोकेन समभिप्लुतं पारं शोकार्णवस्याशु प्रलपन्तं पुनः पुनः प्रत्युवाचात कैकेयी रौद्रतरं वचः यदि दत्त्वा वरौ राजन् पुनः प्रत्यनुतप्यसे धार्मिकत्वं कथं वीर पृथिव्यां कथयिष्यसि यदा समेता बहवस्त्वया राजर्षयः सह कथयिष्यन्ति धर्मज्ञ तत्र किं प्रतिवक्ष्यसि यस्याः प्रसादे जीवामि या च मामभ्यपालयत् तस्या कृता मया मिथ्या कैकेय्या इति वक्ष्यसि किल्बिषं त्वं नरेन्द्राणां करिष्यसि नराधिपयोधत्वा वरमद्यैव पुनरन्यानि भाषसे शैभ्यश्येन कपोतीति स्वमांसं पक्षिणे ददौ अलर्कश्चक्षुषी दत्त्वा
जगाम गतिमुत्तमां सागरसमयं कृत्वा न वेलामति वर्तते समयं मानृतं काशीं काशीः पूर्ववृत्तमम् अनुस्मरन् सत्वं धर्म परित्यज्य रामं राज्येऽपि शच्य च सह कौसल्यया नित्यं रन्तुमिच्छसि दुर्मते भक्त्वधर्मो धर्मो वा सत्यं वा यदि वानृतं यत्त्वया संश्रुतं मह्यं तस्य नास्ति व्यतिक्रमः अहं हि विषमद्यैव पीत्वा बहुतवाग्रतः पश्यतस्ते मरिष्यामि रामो यद्यभिषिच्यते एकाहमपि पश्येयं यद्यहं राममातरम् अञ्जलिं प्रति गृह्णन्तीं श्रेयो ननु मृतिर्मम भरतेनात्मना चाहं शपेते मनुजातिप यथा नान्येन तुष्येयं मृते रामविवासनात् एतावदुक्त्वा वचनं कैकेयी विररामः विलपन्तं च राजानं न प्रतिव्याजहारसा श्रुत्वा तु राजा कैकेया वाक्यं परमशोभनं रामस्य च वने वासम् ऐश्वर्यं भरतस्य च नाभ्यभाषत कैकेयीं मुहूर्तं व्याकुलेन्द्रियः प्रैक्षता निमिषो देवीं प्रियमप्रियवादिनीं तां हि वज्रसमां वाचम् आकर्ण्य हृदया प्रियां दुःखशोकमयीं श्रुत्वा राजा न सुखितो भवत् स देव्या व्यवसायं च घोरं च शपथं कृतं ध्यात्वा रामेति निश्वसित् छिन्नतरु रिवापत नष्टचित्तो यथोन्मत्तो विपरीतो यथातुरः हृततेजा यथा सर्पो बभूव जगतीपतिः दीनया तुरया वाचा इति होवाच कैकयीम् अनर्थमिम अर्थाभं केन त्वमुपदेशिता भूतोपहत चित्तेन ब्रुवन्ति मां न लज्जसे शीलव्यसनमे तत्ते नाभिजानाभ्यहं पुरा बालायास्तत् विदानीं ते लक्षये विपरीतवत् कुतो वा ते भयं जातं या त्वमेवं विधंवरं राष्ट्रे भरतमासीनं वृणीषे राघवं वने विरमैतेन भावेन त्वमेतेनानृतेन च यदि भर्तुः प्रियं कार्यं लोकस्य भरतस्य च नृशंसे पापसंकल्पे क्षुद्रे दुष्कृतकारिणी किन्नु दुःखमलीकं वा मयि रामे च पश्यसि न कथञ्चिद्धते रामाद् भरतो राज्यमावसेत् रामादपि हितं मन्ये धर्मतो बलवत्तरं कथं वक्ष्यामि रामस्य वनं गच्छेति भाषिते सुखशर्णं विवर्णन्तु यतैवेन्दुमुपप्लुतं तां तु मे सुकृतां बुद्धिं सुहृद्भिः सह निश्चितां कथं द्रक्ष्याम्यत् यपावृत्तां परैरिव हतां च मुं किं मां वक्ष्यन्ति राजानो नानादिग्भ्यः समागताः बालोऽवतायमैक्ष्वाकश्चिरं राज्यमकारयत् यदा हि बहवो वृद्धा गुणवन्तो बहुश्रुताः परिप्रक्ष्यन्ति काकुत्स्थं वक्ष्यामीह कथं तदा कैकेया क्लिश्यमानेन पुत्रः प्रव्राजितो मया
यदित सत्यं ब्रवीत्येतत् तत् सत्यं भविष्यति किं मां वक्ष्यसि कौसल्या किं मां वक्ष्यति कौसल्या राघवे वनमास्थिते किं चैनां प्रतिवक्ष्यामि कृत्वा विप्रियमीदृशं यदा यदा च कौसल्या दासीव च सखीव च भार्या भगिनीवश्च मातृवच्छोपतिष्ठति सततं प्रियकामा मे प्रियपुत्रा प्रियं वदा न मया सत्कृता देवी सत्कारार्हा कृते तव इदानीं तत्तपति मां यन्मया सुकृतं त्वयि अपत्यव्यञ्जनोपेतं भुक्तमन्नभिवातुरम् विप्रकारञ्च रामस्य सम्प्रयाणं वनस्य च सुमित्रा प्रेक्ष्य वै भीता कथं मे विश्वसिष्यति कृपणं भत वैदेही श्रोष्यति द्वयमाप्रियं मां च पञ्च पञ्चत्वमापन्नं रामं च वनमाश्रितं वैदेही भत मे प्राणं छोचन्ति क्षपयिष्यति हीना हिमवतः पार्श्वे किन्नरेणेव किन्नरी न हि राममहं दृष्ट्वा प्रवसन्तं महावने चिरं जीवितुमाशंसे रुदन्तीं चापि मैथिलीं सा नूनं विधवा राज्यं सपुत्रा कारयिष्यति कारयिष्यसि सा नूनं विधवा राज्यं सपुत्रा कारयिष्यसि नहि प्रव्राजिते रामे देवी जीवितुमुत्सहे सतीं त्वामहमत्यन्तं व्यवस्याभ्यसतीं सतीं रूपिणी विषसंयुक्तां पीत्वेव मदिरां नरः अनृतै भत मां सान्त्वैः सान्त्वयन्ति स्म भाषसे गीतशब्देन संरुध्य लुब्धो मृगमिवावधीः अनार्य इति मामार्याः पुत्रविक्रायकं ध्रुवं विकरिष्यन्ति रत्यासु सुरापं ब्राह्मणं यथा अहो दुःखमहो कृच्छ्रं यत्र वाच क्षमेतव दुःखमेवं विधं प्राप्तं पुरा कृतमिवाशुभम् स्थिरं खलु मया पापे त्वं पापे नापि रक्षिता अज्ञानादुपसम्पन्ना रज्जुरुद्बन्धनीयता रममानस्त्वया साधं मृत्युं त्वां नाभिलक्ष्ये बालो रहसि हस्तेन कृष्णसर्पमिवास्पृशं तन्तु मां जीवलोकोऽयं नूनमाक्रोष्टमर्हति मया ह्यपितृकः पुत्र समहात्मा दुरात्मना बालिशो भतकामात्मा राजा दशरथो भृशं स्त्रीकृते यः प्रियं पुत्रं वनं प्रस्थापयिष्यति वेदैश्च ब्रह्मचर्यैश्च गुरुभिश्चापि कर्षितः भोगकाले महत्कृच्छ्रम् पुनरेव प्रपत्स्यते नालं द्वितीयं वचनं पुत्रो मां प्रतिभाषितुं सवनं प्रव्रजेत्युक्तो भाडमित्येव वक्ष्यति यदि मे राघवः कुर्याद् वनं गच्छेति चोदितः प्रतिकूलं प्रियं मे स्यान्न तु वत्सः करिष्यति शुद्धभावो हि भावं मे न तु ज्ञास्यति राघवः सवनं प्रव्रजेत्युक्तो भाटमित्येव वक्ष्यति राघवे हि वनं प्राप्ते सर्वलोकस्य धिक्कृतं मृत्युरक्षमणीयं मां नयिष्यति यमक्षयं मृते मयि गते रामे वनं मनुज पुङ्गवे इष्टे मम जने शेषे किं पापं प्रतिपत्स्यते पत्स्यसे
कौसल्या मां च रामं च पुत्रौ च यदि हास्यति दुःखान्यसहति देवी मामेवानुगमिष्यति कौसल्यां च सुमित्रां च मां च पुत्रौ स्त्रिभिः सह प्रक्षिप्य नरके सा त्वं कैकेयी सुखिता भव मया रामेण च त्यक्तं शाश्वतं सत्कृतं गुणैः इक्ष्वाकुकुलमक्षोभ्यामकुलम् आकुलं पालयिष्यसि प्रियं चेद् भरतस्यैतद् राम प्रव्राजनं भवेत् मा स्म मे भरतः काशी प्रेतकृत्यं गतायुषः हन्ता नार्ये ममा मित्रे सकामा भव कैकयी मृते मयि गते रामे वनं पुरुषपुङ्गवे सेदानीं विधवा राज्यं सपुत्र कारयिष्यसि त्वं राजपुत्री दैवेन न्यवसो मम वेश्मनि अकीर्तिश्चातुला लोके ध्रुवः परिभवश्च मे सर्वभूतेषु चावज्ञा यथा पापकृतस्तथा कथं रथैर्विभृत्यात्मा कथं रथैर्विभूर्यात्मा राजाश्चैव चैश्च मुहुर्मुहुः पद्भ्यां रामो महारण्ये वत्सो मे विचरिष्यति यस्य चाहरसमये सूदाः खण्डलाधारिणः अहं पूर्वा पचन्ति स्म प्रसन्नाः पानभोजनं सकतं नु कषायानि तिक्तानि कटुकानि च भक्षयन् वन्यमाहारं सुतो मे वर्तयिष्यति महार्हवस्त्रं सम्बद्धो भूत्वा चिरसुखोचितः काषाय परिधानस्तु कथं रामो भविष्यति कस्येदं दारुणं वाक्यम् एवं विधम् अपीरितं रामस्यारण्यगमनं भरस्याभिषेचनम् दिगस्तु योषितो नाम षटा स्वार्थपरायणाः न ब्रवीमि स्त्रियः सर्वा भरतस्यैव मातरम् अनर्थभावेऽर्थपरे नृशंसे ममनुतापाय निवेशितासि किमप्रियं पश्यसि मन्निमित्तं हितानुकारिष्यतवापि रामे अनर्थभावेऽर्थ परे नृशंसे ममानुतापाय निवेशितासि किमप्रियं पश्यसि मन्निमित्तं हितानुकारिण्य भवापि रामे परित्यजेयुः पितरोऽपि पुत्रान् भार्यापतींश्चापि कृतानुरागाः कृत्स्नं हि सर्वं कुपितं जगत् स्याद् दृष्ट्वैव रामं व्यसने निमग्रम् रामं व्यसने निमग्रम् अहं पुनर्देवकुमाररूपम् अलङ्कृतं तं सुतमाव्रजन्तं नन्दामि पश्यन्निव दर्शनेन भवामि दृष्ट्वैव पुनर्युवेव विना हि सूर्येण भवेत्र वर्षता वज्रधरेण वापि रामं तु गच्छन्तमितः समीक्ष्य जीवेन कश्चित्विति अतिचेतनामे विनाशकामामहितामि मित्रामवासयं मृत्युमिवात्मनस् मनस्त्वां चिरं भताङ्गेन धृतासि सर्पी महाविषातेन हतोऽस्मि मोहात् मया च रामेण स लक्ष्मणेन प्रशास्तु हीनो भरतस्त्वया सह पुरं च राष्ट्रं च निहत्य बान्धवान् ममाहितानां च भवाभिभाषिर्ना नृशंसवृत्
ते व्यसन प्रहारिणी प्रसह्य वाक्यम यदि यदि आद्य भाषसे न नाम तेने तेन सुखा सुखां पतन्त्यगो विशीर्यमाणा दशना सहस्रधा न किञ्चिदाहाहितमप्रियं वचो न वेति रामपरुषानि भाषितुं कथन्तु रामेह्यभिरामवादिनि ब्रवीषि दोषान् गुणनित्य सम्मते प्रताभ्यम् मा प्रज्वल वा प्रताभ्य वा प्रज्वल वा प्रणश्य वा सहस्रशो वा स्फुटिता महीं व्रज न ते करिष्यामि वचः सुदारुणं समाहितं केकय राजपांसने क्षुरोपमां नित्यमसन् प्रियं वदाम प्रदुष्टभावां स्वकुलोपघातिनीं न जीवितुं त्वां विषहे मनोरमां दिदक्षमानां हृदयं सबन्धनं न जीवितं मेऽस्ति कुतः पुनः सुखं विनात्मजेनात्मवतां कुतो रतिः ममाहितं देवि न कर्तुमर्हसि स्पृशामि पादावपि ते प्रसीद मे न भूमिपालो विलपन्ननाथ वत्स्त्रियो गृहीतो हृदयेति मात्रया पपात देव्याश्चरणौ प्रसारिता उभा सम्प्राप्य यथा तुरस्तता इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे द्वादशः सर्गः।